पुत्री पुत्री उत्तिष्ठ, अद्य योगदिनमस्ति, उत्तिष्ठ। जगति सर्वत्र सर्वे जनाः योगाभ्यासं कुर्वन्तः सन्ति, त्वं निद्रासि वा? उत्तिष्ठ। अम्ब, अद्य त्यजतु, श्वः आरभ्य निश्चयेन योगाभ्यासं करिष्यामि। न न न न, अद्यारभ्य एव योगाभ्यासं प्रतिदिनं करणीयं। ह्यस्तनरात्रौ एव मया उक्तं किल, श्वः योगदिनमस्ति, श्वः आरभ्य प्रतिदिनं प्रातरुत्थाय त्वया योगाभ्यासः करणीयः इति। शीघ्रम् उत्तिष्ठ पुत्री, योगाभ्यासः आरोग्यार्थम् अति उत्तमः अस्ति। अम्ब, 10 निमेषानन्तरम् आगमिष्यामि। किम्, इतोपि 10 निमेषपर्यन्तं स्वप्तुम् इच्छसि वा? न न न, इदानीमेव उत्थाय आगच्छ, अहं प्रतीक्षां करोमि। वयं सर्वे मिलित्वा योगाभ्यासं कुर्मः, शीघ्रमेव आगच्छ। अद्यारभ्य प्रतिदिनं योगाभ्यासं करिष्यामि इति सङ्कल्पं स्वीकुरु। उत्तिष्ठ, चतुरा अस्ति किल, उत्तिष्ठ। मम पुत्री उत्थाय आगतवती, इदानीं वयं सर्वे योगाभ्यासं कुर्मः। भवन्तः सर्वे अपि सदृढस्वास्थ्यर्थं प्रतिदिनं योगाभ्यासं कुर्वन्ति किल?